नवदुर्गायै नमः। अथ चतुर्थोऽध्यायः। अथ ध्यानम्। ॐ कालाभाभं कटाक्षैररिकुलभयदं मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्याये दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामैः। ॐ ऋषिरुवाच शक्रादय सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनिसुरा रिबले च दिव्यां तां तुष्टुः प्रणतिनम्रशिरोधरां सां वाग्भिः प्रहर्षपुलगोद्गमचारुदेहां दिव्यायया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्यां तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नतास्म विदधातु शुभानिशानः। यस्याः प्रभावमतुलं भगवानन्तो ब्रह्माहस न हि वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु। या श्रीः स्वयं सुकृतिनां भवनेष्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजना प्रभवस्य लज्जा तां त्वां नताः स्म परिपालय देवि विश्वम्। किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुरक्षयकारि भूरिं किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देवसुरदेवगणादिकेषु हेतु समस्तजगतां त्रिगुणापि दोषैर्ज्ञायसे हरिहरादिभिरप्यपारां सर्वाश्रयाखिलमिदं जगदं सभूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्यां यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवीं स्वाहासि वै पितृगणस्य च तृप्तिहेतु रुचार्यसे त्वमत एव जनहि स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रतात्वमभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी शब्दात्मिका सुविमलर्यजुषां निधानं मुद्गीरथम्यपदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्त्रिहन्त्रीं मेधासि देवी विदिताखिलशास्त्रसारां दुर्गासि दुर्गभवसागरनौरसङ्गां श्रीकैटभारिहृदयैककृताधिवासां गौरी त्वमेव शशिमौलिकृत्य प्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्रबिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रेरितमतरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रिकुटीकरालमुद्य च साङ्गसदृशा सवियन्न सद्यः प्राणान् मुमोच महिषास्ततीव चित्रं कैर्जीव्यते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमिददनैव यतस्तमेत
नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यस्त इव निभृतात्मजभृत्यदारा येषां सदा भ्युदयदा भवति प्रसन्ना रम्याणि देवी सकलानि सदैव कर्माण्यत्यादृतः प्रतिदिनं सुकृति करोति स्वर्गं प्रयाति च ततो भवति प्रसादात् लोकत्रयेऽपि फलदा ननु देवि तेन दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभां ददासि दारिद्र्य दुःख भयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता एभिर्हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापम् संग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्प्रीति नूनमहितां विनिहंसि देवी दृष्टैव किं न भवति प्रकरोति भस्म सर्वासुरा नरिषु यत् प्रहिणोषि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति ते स्वपितेति साध्वी खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः शूलाग्रकान्तिनिवहेन दृशो सुराणाम् यन्नागता विलयमं सुमदिन्दुखण्डयोग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तसमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्त्री ऋतदेव पराक्रमाणां वैरीष्वपि प्रकटितैव तया त्वयेत्थम् कीनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारिपुत्रं चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वयैव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनितेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्तमस्माकमुन्मदसुरारिभवं नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पायि जाप्यजानी स्वनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरीं सौम्यानि यानि रूपाणि त्रैलोक्य विचरन्ति ते यानि चात्यर्धघोराणि तैरक्षस्मांस्तथा भुवं खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गिनी तेरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तुता सुरैर्दिव्यैः कुसुमैर्नन्दनुद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् दिव्युवाच प्रियतां कृतसाः सर्वे यदस्मत्तुभिवाञ्छितं देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरो देयस्त्वयास्माकं महेश्वरीं संस्मृता त्वं नो हिंसेधा परमापदः यस्मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलाननेन तस्य पितर्दिवि भवैर्धनदारादिसम्पदां वृद्धये स्मत्प्रसन्नात्वं भवेथाः सर्वदाम्बिके ऋषिरुवाच
इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेतुक्त्वा भद्रकाली बहुवान्तर्हिता निर्वहम् इति तत्कथितं भूप सम्भूता सा यथा पुरां देवी देवशरीरेभ्यो जगत्त्रयहितैषिणीं पुनश्च गौरीदेहात्सा समुद्भूता यथाभवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानाम् उपकारिणी तत्शृणुष्व मया ख्यातं यथावत् कथयामि ते। ह्रीं ॐ हरिः ॐ तत्सत्। श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये चतुर्थः।